अथ श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 29 श्रीशुक उवाच भगवानपि तारात्रीः शरदोत्फुल्लमल्लिकाः वीक्ष्य रन्तुं मनश्चक्रे योगमायामुपाश्रितः तदोडुराजः ककुभः करैर्मुखं प्राच्या विलिम्पन्नरुणेन शन्तमैः सचर्षणीनामुदगाच्छुचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनञ्च तत्कोमलगोभिरञ्जितं जगौकलं वामदृशां मनोहरम् निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसाः आजग्मुरन्योन्यमलक्षितोद्यमाः स यत्र कान्तो जवलोलकुण्डलाः दुहन्त्योऽभिययुः काश्चित् दोहं हित्वा समुत्सुकाः पयोधिश्रित्य संयावम् अनुद्वास्यापराययुः परिवेशयन्त्यस्तद्धित्वा पाययन्त्यः शिशून् पयः शुश्रूषन्त्यः पतीन् काश्चित् अश्नन्तोपास्य भोजनं लिम्पन्त्यः प्रमृजन्त्योऽन्याः अञ्जन्त्यः काश्च लोचने व्यत्यस्तवस्त्राभरणाः काश्चित् कृष्णान्तिकं ययुः तावार्यमाणाः पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृतात्मानः नन्यवर्तन्तमोहिताः अन्तर्गृहगताः काश्चित् गोप्यो लब्धविनिर्गमाः कृष्णं तद्भावनायुक्ताः दध्युर्मीलितलोचनाः दुस्सह प्रेष्ठविरह तीव्रतापधुताशुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्त्या क्षीणमङ्गलाः तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः जहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः। राजोवाच कृष्णं विदुः परङ्कान्तं न तु ब्रह्मतया मुने गुणप्रवाहो परमः तासां गुणधियां कथम्। श्रीशुक उवाच उक्तं पुरस्तादेतत्ते चैद्यसिद्धिं यथा गतः द्विषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतो नृपा अव्ययस्याप्रमेयस्य निर्गुणस्य गुणात्मनः कामं क्रोधं भयं स्नेहम् ऐक्यं सौहृदमेव च नित्यं हरौ विदधतः यान्ति तन्मयतां हिते न चैवं विस्मयः कार्यः भवता भगवत्यजे योगेश्वरेश्वरे कृष्णे यत एतद्विमुच्यते। तादृष्ट्वान्तिकमायाताः भगवान् व्रजयोषितः अवदद्वदतां श्रेष्ठः वाचः पेशैर्विमोहयन्। श्रीभगवानुवाच स्वागतं वो महाभागाः
प्रियं किं करवाणि वः व्रजस्यानामयं कच्चित् ब्रूता गमनकारणं रजन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियातव्रजं नेह स्थेयं स्त्रीभिः सुमध्यमाः मातरः पितरः पुत्राः भ्रातरः पतयश्च वः विचिन्वन्ति ह्यपश्यन्तः मा कृड्वं बन्धुसाध्वसं दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुनानिललीलैजत्तरुपल्लवशोभितं तद्यातमाचिरङ्गोष्ठं शुश्रूषध्वं पतीन् सतीः क्रन्दन्ति वत्सा बालाश्च तान् पाययत दुह्यत अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगता ह्युपपन्नं वः प्रीयन्ते मयि जन्तवः भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण्यः प्रजानां चानुपोषणं दुःशीलो दुर्भगो वृद्धो जडो रोग्यधनोऽपि वा पतिस्त्रीभिर्न हातव्यः लोकेप्सुभिरपातकी अस्वर्ग्यमयशस्यञ्च फल्गुकृच्छ्रं भयावहं जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रियाः श्रवणाद्दर्शनाध्यानात् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहान्। श्रीशुक उवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितं विषण्णा भग्नसङ्कल्पाः चिन्तामापुर्दुरत्ययां कृत्वा मुखान्यवशुचः श्वसनेन शुष्यत् बिम्बाधराणि चरणेन भुवं लिखन्त्यः अस्रैरुपात्तमशिभिः कुचकुङ्कुमानि तस्थुर्मृजन्त उरुदुःखभरास्म तूष्णीम् प्रेष्ठं प्रियेतरमिव प्रतिभाषमाणं कृष्णं तदर्थविनिवर्तितसर्वकामाः नेत्रे विमृज्य रुदितोपहते स्म किञ्चित् संरम्भ गद्गदगिरो ब्रुवतानुरक्ताः गोप्य ऊचुः मैवं विभोर्हति भवान् गदितुं नृशंसं सन्त्यज्य सर्वविषयांस्तव पादमूलं भक्ता भजस्व दुरवग्रहमात्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षून् यत्पत्यपत्यसुहृदामनुवृत्तिरङ्ग स्त्रीणां स्वधर्म इति धर्मविदात्वयोक्तम् अस्त्वेवमेतदुपदेशपदे त्वयीशे प्रेष्ठो भवांस्तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि कुशलास्व आत्मन् नित्यप्रिये पतिसुतादिभिरार्तिदैः किम् तन्नः प्रसीद परमेश्वरमास्मच्छिन्द्याः आशान्धृतान् त्वयि चिरादरविन्दनेत्रा चित्तं सुखेन भवतापहृतं गृहेषु यन्निर्विशत्युतकरावपि गृह्य कृत्ये पादौ पदं न चलतस्तव पादमूलात् यामः कथं व्रजमथो करवाम किं वा
सिञ्चाङ्गनस्त्वदधरामृतपूरकेण हासावलोक कलगीतजहृच्छयाग्निं नो चेद्वयं विरहजाग्नियुपयुक्तदेहाः ध्यानेन याम पदयोः पदवीं सखेते यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्म तत्प्रभृति नान्यसमक्षमङ्ग स्थातुं त्वयाभिरमता बत पारयामः। श्रीर्यत्पदाम्बुजरजश्चकमे तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्यजुष्टम् यस्यास्ववीक्षणकृतेऽन्यसुरप्रयासः तद्वद्वयं च तव पादरजः प्रपन्नाः तन्नः प्रसीद वृजिनार्दनतेऽङ्घ्रिमूलं प्राप्ता विसृज्य वसतिस्त्वदुपासनाशाः त्वत्सुन्दरस्मितनिरीक्षणतीव्रकाम तप्तात्मनां पुरुषभूषण देहि दास्यम् वीक्ष्यालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधं हसितावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षश्रियैकरमणं च भवामदास्यः कास्त्र्यङ्गते कलपदायितमूर्च्छितेन सम्मोहितार्यचरितान्न चलेत् त्रिलोक्यां त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गोद्विजद्रुममृगाः पुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगोप्ता तन्नो निधेहि करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणाम्। श्रीशुक उवाच इति विक्लवितन्तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपीः आत्मा रामोऽप्यरीरमत् ताभिः समेताभिरुदारचेष्टितः प्रियेक्षणोत्फुल्लमुखीभिरच्युतः उदारहासद्विजकुन्ददीधितिः व्यरोचतैणाङ्क इवोडुभिर्वृतः उपगीयमान उद्गायन् वनिताशतयूथपः मालां बिभ्रद्वै जयन्तीं व्यचरन्मण्डयन् वनं नद्याः पुलिनमाविश्य गोपीभिर्हिमवालुकं रेमे तत्तरलानन्दकुमुदामोदवायुना बाहुप्रसारपरिरम्भकरालकोरु निवीस्तनालभन नर्मनखाग्रमात्पातैः क्ष्वेल्यावलोकहसितैर्व्रजसुन्दरीणाम् उत्तम्भयन् रतिपतिं रमयाञ्चकार एवं भगवतः कृष्णात् लब्धमाना महात्मनः आत्मानं मे निरे स्त्रीणां मानिन्योऽभ्यधिकं भुवि तासां तत्सौभगमदं वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय तत्रैवान्तरधीयत इति श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडावर्णनं नाम 39 अथ श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 30 श्रीशुक उवाच अन्तर्हिते भगवती सहसैव व्रजाङ्गनाः अतप्यंस्तमचक्षाणाः करिण्य इव यूथपम्
गत्यानुरागस्मितविभ्रमेक्षितैः मनोरमालापविहारविभ्रमैः आक्षिप्तचित्ताः प्रमदारमापतेः तास्ता विचेष्टा जगृहुस्तदात्मिकाः गतिस्मितप्रेक्षणभाषणादिषु प्रियाः प्रियस्य प्रतिरूढमूर्तयः असावहन्त्वित्यबलास्तदात्मिकाः न्यवेदिषुः कृष्णविहारविभ्रमाः गायन्त्य उच्चैरमुमेव संहताः विचिक्युरुन्मत्तकवद्वनाद्वनं पप्रच्छुराकाशवदन्तरं बहिः भूतेषु सन्तं पुरुषं वनस्पतीन् दृष्टो वः कच्चिदश्वत्था प्लक्षन्यग्रोधनो मनः नन्दसूनुर्गतो हृत्वा प्रेमहासावलोकनैः कच्चित्कुरबकाशोकनागपुन्नागचम्पकाः रामानुजो मानिनीनाम् इतो दर्पहरस्मितः कच्चित्तुलसी कल्याणी गोविन्दचरणप्रिये सहत्मालिकुलैर्बिभ्रत् दृष्टस्तेति प्रियोच्युतः मालत्यदर्शिवः कच्चित् मल्लिके जातियूथिके प्रीतिं वो जनयन्यातः करस्पर्शेन माधवः चूतप्रियाल पनसासनकोविदार जम्बवर्कबिल्व बकुलाम्रकदम्बनीपाः येन्ये परार्थभवकायमुनोपकूलाः शंसन्तु कृष्णपदवीं रहितात्मनाम्नः किन्ते कृतं क्षितितपोबत केशवाङ्घ्रि स्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासी अप्यघ्रिसम्भव उरुक्रमविक्रमाद्वा आहो वराह वपुषः परिरम्भणेन अप्येण पत्न्युपगतः प्रिययेह गात्रैः तन्वन्दृशां सखि सुनिर्वृतिमच्युतो महा कान्ताङ्गसङ्गकुचकुङ्कमरञ्जितायाः कुन्दस्रजः कुलपतेरिह वाति गन्धः बाहुं प्रियां स उपधाय गृहीतपद्मः रामानुजस्तुलसिकालिकुलैर्मदान्धैः अन्वीयमान इह वस्तरवः प्रणामं किं वाभिनन्दति चरन् प्रणयावलोकैः पृच्छते मालता बाहून् अप्याश्लिष्टा वनस्पतेः नूनं तत्करजस्पृष्टाः बिभ्रत्युत्पुलकान्यहो इत्युन्मत्तवचो गोप्यः कृष्णान्वेषणकातराः लीला भगवतस्तास्ता ह्यनुचक्रुस्तदात्मिकाः कस्याश्चित्पूतनायन्त्याः कृष्णायन्त्यपिबत्स्तनं तोकायित्वा रुदत्यन्या पदाहन् शकटायतीं दैत्यायित्वा जहारान्याम् एका कृष्णार्धभावनां रिङ्गयामास काप्यङ्घ्री कर्षन्ती घोषनिस्वनैः कृष्णरामायिते द्वे तु गोपायन्त्यश्च काश्चन वत्सायतीं हन्ति च अन्या तत्रैका तु बकायतीम् आहूय दूरगायद्वत् कृष्णस्तमनुकुर्वतीं वेणुं क्वणन्तीं क्रीडन्तीम् अन्याः शंसन्ति साध्विती कस्याञ्चित् स्वभुजं यस्यां चलन्त्याः पराननु कृष्णोऽहं पश्यत गतिं ललितामिति तन्मनाः माभैष्टवातवर्षाभ्यां तत्राणं विहितं मया इत्युक्त्वैकेन हस्तेन यतन्त्युन्निदधेम्बरम् आरुह्यैकापदाक्रम्य शिरस्याः परां नृपा दुष्टाहे गच्छ जातोऽहं खलानां ननु दण्डधृक्
तत्रैकोवाच हे गोपाः दावाग्निं पश्यतोल्बणं चक्षूंष्याश्वपि बध्वम्बो विधास्ये क्षेममञ्जसा बद्धान्यया सृजा काचित् तन्वी तत्र उलूखले बध्नामि भाण्डभेत्तारं हय्यङ्गवमुषन्त्विति भीता सुदृक्पिधायास्यं भेजे भीतिविडम्बनम् एवं कृष्णं पृच्छमानाः वृन्दावनलतास्तरून् व्यचक्षतवनोद्देशे पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोर्महात्मनः लक्ष्यन्ते हि ध्वजाम्भोज वज्राङ्कुशयवादिभिः तैस्तैः पदैस्तत्पदवीम् अन्विच्छन्त्योऽग्रतो बलाः वध्वाः पदैः सुपृक्तानि विलोक्यार्ताः समब्रुवन् कस्याः पदानि चैतानि यातायानन्दसूनुना हंसन्यस्तप्रकोष्ठायाः करेणोः करिणा यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो यामनयद्रहः धन्या अहो अमी आल्यः गोविन्दाङ्घ्रियब्जरेण वः यान् ब्रह्मेशौरमादेवी दधुर्मूर्ध्न्यघनुत्तये अस्या तस्या अमोनिनः क्षोभं कुर्वन्त्युच्चैः पदानि यत् यैकापहृत्य गोपीनां रहो भुङ्क्तेच्युताधरं न लक्ष्यन्ते पदान्यत्र तस्या नूनं तृणाङ्कुरैः खिद्यत् सुजाताङ्घ्रितलाम् उन्निन्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधूं गोप्यः पश्यत कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोर्महात्मना अत्र प्रसूना वचयः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे एते पश्यता सकले पदे केशप्रसाधनं त्वत्र कामिन्याः कामिना कृतं तानि चूडयता कान्ताम् उपविष्टमिह ध्रुवं रेमे तया चात्मरतः आत्मा रामोऽप्यखण्डितः कामिनां दर्शयन् दैन्यं स्त्रीणाञ्चैव दुरात्मताम् इत्येवं दर्शयन्त्यस्ताः चेरुर्गोप्यो विचेतसः याङ्गोपीमनयत्कृष्णः विहायान्यास्त्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषितां हित्वा गोपीः कामयानाः मामसौ भजते प्रियः ततो गत्वा वनोद्देशं दृप्ता केशवमब्रवीत् न पारयेऽहं चलितुं नय मां यत्र ते मनः एवमुक्तः प्रियामाह स्कन्ध आरुह्यतामिति ततश्चान्तर्दधे कृष्णः सावधूरन्वतप्यत हा नाथ रमणप्रेष्ठ क्वासि क्वासि महाभुज दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतः मार्गं गोप्यो विदूरितः ददृशुः प्रियविश्लेष मोहितां दुःखितां सखीं तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरात्म्यात् विस्मयं परमं ययुः ततो विशन्वनं चन्द्रज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य
ततो निववृतुस्त्रियः तन्मनस्कास्तदालापाः तद्विचेष्टास्तदात्मिकाः तद्गुणानेव गायन्त्यः नात्मा गाराणि सस्मरुः पुनः पुलिनमागत्य कालिन्द्याः कृष्णभावनाः समवेता जगुः कृष्णं तदा गमनकाङ्क्षिताः इति श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां कृष्णान्वेषणं नाम 30ोऽध्यायः। अथ क्षमा प्रार्थना। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। अथ भगवत्समर्पणं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अथ लोकक्षेमप्रार्थना। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अथ मङ्गलं श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।